भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। नमः पुनरेकवारं। तर्हि कियत्पर्यन्तं वयं पठितवन्तः? चतुर्दशतमश्लोकस्य पठनम् अभवत् इति दृश्यते। गुरुराज महोदय अग्रे 15 श्लोकस्य विवरणं करोतु कृपया। तावदेव खलु? न 14 न करोतु, अहं करोमि। भवती न कृतवती। अस्तु अस्तु, तर्हि बहु शनैः शनैः वदति भवती। अस्तु वदतु। भवती सज्जा अस्ति वा? आम्। अस्तु, स्क्रीन् शेर्। तस्मात् पूर्वं सर्वे मिलित्वा एकवारं पठामः वा? तस्मात् पूर्वं सर्वे मिलित्वा एकवारं सर्वान् श्लोकान् पठामः वा इति चिन्तनम्। अस्तु, तर्हि कोऽपि सर्वे मिलित्वा पठिष्यामः वा? कोऽपि आरम्भं करोतु, वयं सर्वे अनुसरामः। कः पठति? शैलजा महोदय पठति वा? पेमाराजु महोदय? अस्तु महोदय। हा। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदम्। एकैकं पदं कुर्मः वा? भवती प्रत्येकस्मिन् पङ्क्तौ भागद्वयम् अस्ति खलु? एकस्य भागस्य पठनं कृत्वा भवती विरामं करोतु, वयमपि अनुसरामः। ओके। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं। सर्वे तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं। सर्वेषां सह एव ध्वनि वा? सर्वे किमर्थं न गायन्ति? हा, भवती अग्रे। अन्म्यूट् न कृतं। सर्वे कृपया अन्म्यूट् कुर्वन्तु, सर्वे मिलित्वा गायन्तु कृपया। भवती पुनरेकवारं क्षम्यताम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। नारदं परिप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान्। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान्। धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः। धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः। चारित्रेण च को युक्तः सर्वभूतेषु को हितः। चारित्रेण च को युक्तः सर्वभूतेषु को हितः। विद्वान् ककसमर्थश्च कश्चैकप्रियदर्शनः। विद्वान् ककसमर्थश्च कश्चैकप्रियदर्शनः।
आत्मवान् को जितक्रोधः वृत्तिमान् को न सूयकः आत्मावाङ्कोजितक्रोधः द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम् महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम्। Anybody else want to do it? अस्तु जेके महोदय करोतु कृपया सर्वे यदा अनुसरन्ति तदा एकस्मिन्नेव गायनस्य प्रयत्नं करोतु तर्हि अन्यः कथं गायति इत्यस्य विषये मा चिन्तां करोतु यथा भवती गायति खलु तदेव अनुसरन्तु सर्वे जेके महोदय आरम्भं करोतु कृपया श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकिर्नारदो वचः चैतत्त्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्या प्रहष्टो वाक्यमब्रवीत् श्रूयतामिति चामन्त्र्य वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः मुने वक्ष्याम्यहं बुद्ध्वा नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी नियतात्मा महावीर्यो धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्रुररिन्दमः अजानुबाहुः सुशिराः सुललाटसुविक्रमः अन्यत् कोऽपि स्मिता महोदय समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान्
समविभक्ताङ्गः स्निग्धवर्णप्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवांशुभलक्षणः पीनवक्षाविशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः धर्मसङ्घश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् प्रजापतिः समः श्रीमान् धातारि पुनिषूदनः प्रजापतिसमः श्रीमान् धातारि पुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता तावदेव महोदय। तावदेव। बहु उत्तमं, बहु उत्तमं। तर्हि प्रायः बालानाम् एतत् मुद्रणं प्रेषयामः, बालेभ्यः। तेषां किं किं वदामः, आत्मविश्वासः वर्धते खलु। उत्तमम् उत्तमं। सर्वे प्रयत्नं कुर्वन्ति इति ज्ञात्वा मम प्रौढाः अपि अत्र प्रयत्नं कुर्वन्ति इति ज्ञात्वा सर्वेषाम् आत्मविश्वासं वर्धेत। अस्तु, तर्हि अग्रिमस्य श्लोकस्य सुनीता महोदया विवरणं कुर्यात्। भवती आरम्भे तस्य पठनं गायनं करोतु। मम स्क्रीन् दृश्यते वा भवती शेर् कुर्वन्ती अस्ति? भवती एव करोतु कृपया। धन्यवादः। मम स्क्रीन् दृश्यते वा? आम् आम्। ज़ूम् इन् कर्तुं शक्यते वा? उत्तमम्। दृश्यते वा? दृश्यते महोदय। Little more zoom in. बहु लघु Zoom in. Full screen. I did that. View page width wise. उत्तमम्। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञः धनुर्वेदे च निष्ठितः। बहु उत्तमम्। श्लोक पदच्छेदः। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। वेद पदच्छेदः नास्ति। पदच्छेदः नास्ति। प्रथम पद वेद वेदाङ्गगत वेदाङ्ग तत्त्वज्ञः पदच्छेदः अस्ति। वेद वेदाङ्ग तत्त्वज्ञः। धनुः सन्धि अस्ति वा? सन्धि अस्ति न, तत्र समस्तपदमस्ति महोदय। सन्धिः न करणीयः तत्र। समस्तपदमस्ति। ज्ञः, कस्य ज्ञः? सः वेदवेदाङ्ग तत्त्वज्ञः। एकमेव पदं खलु? विसर्गसन्धि अस्ति। न न न, अन्तिमे सन्धि भवति, तत्तु सत्यं, किन्तु वेदवेदाङ्ग तत्त्वज्ञ तत्र मध्ये अवसानं मास्तु। उत्तमम्। धनुः वेदे सन्धि अस्ति। धनुर्वेदे धनुः वेदे च निष्ठितः। तत्रापि सन्धि भवति वा न भवति चिन्तयतु। धनुर्वेदे धनुर्वेदे दिस् इस् सन्धि रैट्? विसर्ग सन्धि? न न न, पदं समस्तपदम् अस्ति खलु अत्र वाक्ये। धनुर्वेदः, तस्मिन् धनुर्वेदे।
कः वेदः, कस्य वेदः? धनोः वेदः, धनुर्वेदः, एकमेव वेदः धनुर्वेदे। धनुर्वेदे। हाँ, यदि अत्र धनुः वेदे इति पृथक्तया लिखामः चेत् धनु इति प्रथमा विभक्त्यां भवति। वेदे इति सप्तमी विभक्ति। आम्, तेन दोषः भवति खलु। धनुर्वेदः इति समस्तपदम्, यथा चक्रपाणिः तावदेव। यद्यपि समस्तपदनिर्माणावसरे सन्धिः भवति, वाक्ये साक्षात् सन्धिः न चिन्तनीयः। च निष्ठितः। उत्तमं। तर्हि एकस्मिन्नेव स्थाने सन्धिः अत्र। एकस्मिन् कुत्र? वेदाङ्गतत्त्वज्ञः। उत्तमम्। अग्रे पदपरिचयः। रक्षिता, रक्ष धातु। आई थिंक लास्ट गतसप्ताहे से ऋकार शब्दः, ऋकार स्त्रीलिंग प्रथमवचन, प्रथमा विभक्ति एकवचनं। स्त्रीलिंग कथं? रक्षिता। पितावत्। पितावत्। आम्, प्रकारान्त यद्यपि रकारान्त स्त्रीलिंग नास्ति। अन्ते यदि आकारः दृश्यते तेन भ्रमः भवितुमर्हति, किन्तु यथा भवान् उक्तवान् पिता, तत्रापि अन्ते आकारः, किन्तु ऋकारान्त पुल्लिङ्गपदम्। उत्तमम्। तृतीय विभक्ति। किमर्थं तृतीय महोदय? प्रथमा। पितावत् एव खलु। प्रथमा विभक्ति एकवचनं। अस्तु अस्तु। अर्थः कः? रक्षापालनं करोति इति रक्षिता। संरक्षकः इति दत्तमस्ति अत्र। संरक्षकः इति वयं जानीमः खलु। संरक्षकः सामान्यपदम्। उत्तमम्। अग्रे। स्वस्य मीन्स् सर्वनाम। अत्र किं लिखितवती? सर्व इति किमर्थं भवति? सर्व खलु। सर्वाय प्रायः प्रादेशिकभाषायाः प्रभावः। बहुषु प्रान्तेषु वकारस्य बकारः भवति। सर्वनाम। तर्हि अग्रे किं लिखितवती महोदय? सर्वनाम तत् किमस्ति पदम्? प्रत्यय सर्वनाम पदम्। अस्तु। तर्हि स्वस्य इति किं भवति तत्र? अस्तु, अग्रे लिखितवती महोदय। अकारान्त पुल्लिङ्ग प्रथमविभक्ति एकवचनं। प्रथमा विभक्ति वा? समस्तपदं न, स्वस्य इस् षष्ठी। षष्ठी एकवचनं। षष्ठी, सोरि। समस्त किमर्थं? समर्थ नास्ति। षष्ठी। सः तस्य, स्वः स्वस्य, समस्त नास्ति। परिष्करणम् अनन्तरं करोतु। षष्ठी एकवचनं। आत्मीय, दिस् इस् आत्मीय, आत्मा। न स्वस्य आत्मा मीन्स् मै ओन्। अस्तु, तर्हि आत्मा इति प्रथमा विभक्ति एकवचनरूपं। प्रातिपदिकं किम्? आत्मन्। आत्मन्। तस्य षष्ठी एकवचनं किम्? आत्मनः। आत्मनः। तर्हि स्वस्य इत्यस्य समानार्थकः शब्दः आत्मनः। ओके। अग्रे। धर्मस्य। धर्मस्य धृ धातु। अकारान्त पुल्लिङ्ग षष्ठी। तर्हि अस्मिन् समये, अस्मिन् स्तरे सुबन्तानां धातुविषये चिन्ता मास्तु। यदि स्पष्टतया जानन्ति चेदेव वदतु।
क्रियापदमस्ति चेत् अवश्यमेव वदतु कः धातुः इति। सुबन्तपदमस्ति चेत् यदि बहु स्पष्टतया उक्तमस्ति स्पष्टमस्ति चेदेव वदतु, नो चेत् सुबन्तपदम् इत्येव ज्ञात्वा अग्रे सर्तुं शक्नुमः। तर्हि अत्र अकारान्त पुल्लिङ्ग षष्ठी एकवचनम् एकवचनं उत्तमं। समस्तपदं नास्ति खलु एतदपि? नास्ति, समस्तपदं नास्ति। धर्मस्य कः वा अर्थः? धारण करने का मीन्स स्वभावस्य धर्मस्य धर्म पालन। अग्रे धर्म इति प्रायः सामान्यपदमस्ति, तस्य पुनरेकवारं विश्लेषणम् आवश्यकं नास्ति। कर्तव्यस्य इति वक्तुं शक्नुमः। कर्तव्यः धर्मः खलु, कर्तव्यस्य। अस्तु, परिष्करणम् अनन्तरं करोतु महोदय, अग्रे सरेम। स्वजनस्य अकारान्त पुल्लिङ्ग षष्ठी एकवचनं। स्वस्य जनस्य, स्वः जनस्य। च इस् अव्ययपदः। अव्ययपदम् अस्तु, मध्ये विरामः अपि भवितुं नार्हति अव्ययपदम् अनयोः मध्ये। अग्रे रक्षिता सेम् रकारान्त प्रथमविभक्ति एकवचनं पूर्वे आगतः। वेद वेदांग तत्त्वज्ञः शब्दाः मेलनः। समस्तपदं वेद वेदांग तत्त्वज्ञः च जानाति इति वेद वेदांग तत्त्वज्ञः। तर्हि ज्ञः इत्यस्य स्थाने जानाति इति। तर्हि वेदं वेदांगं तत्त्वं च जानाति। वेदं वेदांगं वेदं नो चेत् वेदान्, बहवः वेदाः। वेदान् वेदान् वेदांगान् तत्त्वान्, तत्त्वम् इति नपुंसकलिङ्गपदं, तत्त्वानि च जानाति। अस्तु, अनन्तरं परिष्करणं करोतु। सर्वे अवगतवन्तः खलु? अस्तु, अग्रे। अत्र अपि पुल्लिङ्ग प्रथम एकवचनं आं लेखनीयं। समस्तपदं यत्र शब्दाः मेलनं लिखितवती भवति खलु, तत्र समस्तपदम् इति लिखतु। तस्य विवरणं कीदृशः शब्दः इति तृतीयस्तम्भे लेखितुं शक्नोति। पुल्लिङ्ग प्रथमविभक्ति एकवचनम्। उत्तमम्। अग्रे सो अहं गिवन् द वेद विद्धातु तस्य आवश्यकता नास्ति। भूर्वेद and vedanga is अस्तु, षड्वेदाङ्गाः शिक्षा कल्पनो व्याकरणं शिक्षा छन्द ज्योतिषी व्याकरणं। तत्त्वज्ञः तत्त्वस्य ज्ञानम् अस्ति चेत् तत्त्वज्ञः। कति तत्त्वानि न लिखितवती भवती? न जानामि। धनुर्वेदे, so अहं लिखामि धनु प्लस वेदे, but it's not needed, right? समस्तपदमस्ति। समस्तपदं तर्हि सप्तमीविभक्ति एकवचनं। पञ्चतत्त्वानि महोदय। न अस्तु अस्तु, अहं पृष्टवान् किन्तु तस्य चर्चा मास्तु इदानीं। क्षम्यताम्। वैदिककालीन धनुर्विद्या। धनुष शकारान्त नपुंसकलिक प्रथमविभक्ति एकवचनं। तस्य चिन्ता मास्तु, किन्तु सकारान्त अस्ति, शकारान्त नास्ति। यदि भवती वक्तुम् इच्छति तर्हि सकारान्त एव, न तु शकारान्त। निष्ठितः
पुल्लिङ्ग प्रथमाविभक्ति एकवचनं वेल् पर्स्ड् अकारान्त पुल्लिङ्ग अकारान्त पुल्लिङ्गे उत्तमम् धनुर्वेदः कीदृशं तदपि अकारान्त पुल्लिङ्ग खलु सप्तमी विभक्ति एकवचनं यत्र लिखितवती भवति उपरि धनुर्वेदे इत्यत्र तत्रापि लिखितव्यम् अग्रे निष्ठितः अन्य शब्दः अस्ति वा भगिनी संस्कृते वेल् वर्स्ड् या निष्ठितः निष्ठा अस्ति चेत् न अत्र तथा नास्ति खलु धनुर्वेदे निष्ठितः कुशलः निपुणः तावदेव निपुणः धनुर्विद्यां सम्यक्तया जानाति सन्धि अत्र एकस्मिन्नेव स्थाने वेद वेदांग तत्त्वज्ञः प्लस धनुः वेद वेदांग तत्त्वज्ञो धनुः विसर्गसन्धि वेद वेदांग तत्त्वज्ञार प्लस धनुः ससजुषुरुः रेफः तर्हि प्रथमे सोपाने वेद वेदांग तत्त्वज्ञस् इति चिन्तनं भवतु वेद वेदांग तत्त्वज्ञस् इति प्रथमं सोपानं तत्र अन्तिमस्य सकारस्य ससजुषोः रोः इत्यनेन रेफादेशः आदेशः रेफस उकारः अतोरोर प्लुता द प्लुते वेद वेदांग तत्त्वज्ञो धनुः आद्गुणः अतोरोरुप्लुतादप्लुते किं वदति अतः परस्य रेफस्य उकार भवति तर्हि अग्रे किं भवेत् अग्रिमस्य पदस्य उकारस्य उकार भवति सत्यं तर्हि द्वितीयं निमित्तं किम् अग्रिमस्य पदस्य प्रथमवर्णः कः भवेत् वेद वेदांगज्ञ न धकारस्य कः अत्र धकारस्य किं धकारेण किं अभवत् अत्र हसि तर्हि कानि सूत्राणि तानि तत्र हसि च तस्मात् पूर्वं हसि च इति सूत्रं कदा आगच्छति अतोरोर्प्लुतादप्लुते इत्यस्मात् पूर्वं परं खलु परम् तर्हि विसर्गसन्धिविषये अपि तत्र स्थापितमस्ति वा सञ्चिकायां भवति अधुना शेर् न कृतवती शेर् करोमि अधुना एकनिमिषं महोदय परपदस्य प्रथमवर्णः अकारः भवेत् महोदय निमित्तानि त्रीणि अस्ति अत्र अतोरोरप्लुतादप्लुते परपदस्य प्रथमवर्णः अकारः भवेत् तत्तु नास्ति अत्र प्रथमवर्णस्य अन्ते रकारः रोः स्थाने सः रकारः रोः स्थाने आगतः तत्र स्थापितवती वा भवती रकारस्य पूर्वम् अकारः एकनिमिषं महोदय अहं नो चेत् एकनिमिषं शेर् करोमि भगिनी कृपया सारयतु अहम् एकनिमिषं कृपया ददातु भवती कृपया सारयतु भगिनी एकनिमिषं ददातु Where did you give? सारयतु
कृपया अत्र अस्ति अनशेयर वा अहं सारयामि। अस्तु तर्हि तत्र आगच्छामः अन्यत् किमपि अस्ति वा भवती कृतवती सुरिता महोदय अन्यत् किमपि अस्ति वा महोदय प्रश्नः अस्ति। वदतु महोदय यदा वयं पठितवन्तः तदा भवान् उक्तवान् ससजुषोः रुः अनन्तरं हसि च आगच्छति, अतोरोरुप्लुतादप्लुते न आगच्छति न आगच्छति अत्र निमित्तमेव नास्ति अतोरुप्लोरुप्लुतादप्लुते इति परपदस्य प्रथमवर्णः अकारः भवेत् अत्र नास्ति तर्हि अत्र हसि च इत्यनेन एव हसि च इत्यत्र अतोरोरुप्लुतादप्लुते इत्यत्र यानि पदानि सन्ति तेषाम् अनुवृत्तिः आहत्य अप्लुतादतः रोः उत् हसि इति भवति हसि च इत्यनेन सः एव विषयः वा भवत्याः I think she needs clarification another one. आम् तदेव तावदेव युबि महोदय वदतु अत्र द्रष्टुं शक्नुमः वा किं महोदय युबि महोदय न दृश्यते अहं न एक्सेस् नास्ति एक्सेस् कृतवती भगिनी कृपया अहम् अधुना प्रेसेंट करोमि किम् आम् करोतु करोतु एकनिमेषम् दृष्टुम् आमां दृश्यते दृश्यते नंबर 4 तत्रैव अस्माकं प्रश्नः आसीत् अत्र न परन्तु विसर्गस्य तत्र गच्छतु अग्रे चतुर्थः इति एतत् किं न न एतत् बो भगो किल अतोरोर एतत् अस्ति चतुर्थम अंशः अस्ति तत्र तथैव हस्यति नास्ति अत्र सूत्रे साक्षात् हस्यति एव अत् एव न तु हस् अत् सूत्रं किं वदति वदतु महोदय महोदय प्रथम भाग 61113 अत एव सत्यं परन्तु अग्रे हसि च इति भिन्नं सूत्रं आम् परन्तु all under the same umbrella उकार सत्यम् अस्तु परन्तु सूत्राणि तु सम्पूर्णतया भिन्नानि खलु एतस्य सूत्रस्य प्रसक्तिः कदा भवति अत्र पश्यतु परपदस्य एकनिमिषं महोदय अनुवृत्तिसहितसूत्रं पठतु अत्र अप्लुताद् अतः रोः उत् अप्लुते अति संहितायाम् अत्र अप्लुतात् अप्लुते इत्यस्य चिन्ता मास्तु अतः रोः इत्युक्ते किम् अकारात् परं यः रः तस्मात् परं यदि अकारः अस्ति अति अस्ति अत् अस्ति तर्हि उत् इति आदेशः प्रथमाविभक्त्यां किं पदम् अत्र उत् इति उत् आदेशः अतः रोः पञ्चम्यन्तं पदे तर्हि अकारात् परं रकारः भवेत् तदनन्तरं परपदस्य प्रथमवर्णः अपि अकारः भवेत् तस्मिन् दशायां रकारस्य स्थाने उकारादेशः अत्र हस् इत्यस्य किमपि नास्ति सत्यम् अस्मिन् सूत्रे हस् इत्यस्य किमपि नास्ति अत्र नास्ति च इति अन्यत् सूत्रम् अस्ति अत्र एव तत्र गच्छतु तत्र किमस्ति पूर्वस्मिन् सूत्रात् बहूनि पदानि अनुवृत्तानि अनुवृत्तिसहितसूत्रम् अप्लुताद् अकारात् परस्य रेफस्य हस्वर्णे परे उकारादेशः तर्हि अत्र धनुर् इत्यस्य धकारः अस्ति हस्वर्णः अस्ति सत्यं महोदय मम एक
comment. सूत्रद्वयम् उकार एव प्राप्नोति। तेन सत्यं कारणेन द्वयं सूत्रम् एक अम्ब्रेला अंडर उकार संधि अंडर। तथा वक्तुं शक्नुमः। That's the purpose of सत्यं the way सत्यं she has written is under ukar sandhi. There are two sutrani. सत्यं So that's the way she has सत्यं portrayed it. किन्तु अस्माकम् उदाहरणं यदस्ति वेदवेदाङ्गतत्त्वज्ञः धनुर्वेदे इत्यत्र अतोरोरुप्लुतादप्लुते इत्यस्य किमपि कार्यं नास्ति। किमपि नास्ति, केवलं हसिच इत्यस्य सत्यम् इति ज्ञातव्यम्। हसिच इति सूत्रे बहूनि पदानि अनुवृत्तानि, सः विषयः भिन्नः। कस्मात् इत्यत्र पदानि अनुवृत्तानि, उदाहरणार्थं संहितायाम् इत्यपि आगच्छति, अधिकारः अस्ति, तत् सर्वः सः विषयः भिन्नः। किन्तु अस्माकम् उदाहरणे केवलं हसिच इत्यस्य सूत्रस्य प्रसक्तिः। Vidya Bhagini, you can clarify the doubt you had on the previous. तत् अहं चिन्तितवती यत् यदा JK महोदय प्रदर्शयति तस्मिन् समये it will be in context. So अधुना is okay. आमामाम् एतत् विषयं स्पष्टम् एव। ओके ओके अस्तु। तर्हि सुनीता महोदय अन्यत् किमपि अस्ति वा? सर्वं समाप्तं भवत्याः विवरणम्? अनुष्टुप्छन्द्। अस्तु। आकाङ्क्षा कृतवती वा भगिनी? आकाङ्क्षा अथवा विग्रहवाक्यं कृतवती। आकाङ्क्षा दृश्यते वा? दृश्यते। आकाङ्क्षा प्रथमवाक्ये कर्ता रामः। आकाङ्क्षायाः आरम्भः कः? प्रथमं सोपानं किम्? प्रथमसोपानं क्रियापदम् अस्ति वा अत्र? क्रियापदं रक्षणं करोति। न, तथा न महोदय। आकाङ्क्षायाः प्रथमसोपानं क्रियापदं खलु? तर्हि अत्र क्रियापदं किम्? रक्षिता। न, रक्षिता इति पितावत्, यथा पिता अस्ति सुबन्तपदं विशेषणं। तर्हि अस्मिन् प्रथमं तु अन्वयवाक्यं किमस्ति इति वदतु। अन्वयवाक्यम् अधः एव लिखितवती खलु? कुत्र अस्ति अन्वयवाक्यम्? अस्ति वा नास्ति? नास्ति। तर्हि वदतु अन्वयवाक्यं किमस्ति? रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। सम्पूर्णश्लोकस्य वदतु। अन्वयवाक्यं स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेद वेदांग धनुर्वेद च निष्ठितः। So Ramah is a karta. Ramah is स्वस्य धर्मस्य स्वजनस्य धर्मस्य रक्षिता स्वजनस्य रक्षिता स्वस्य धर्मस्य स्वजनस्य रक्षिता and निष्ठितः राम सः वेद वेदांग तत्त्वज्ञः धनुर्वेदे च निष्ठितः। सः निष्ठितः। किं क्रियापदं किं? निष्ठितः। धनुर्वेदे निष्ठितः। निष्ठितः इति क्रियापदं कथं भवति? निपुणः इति चिन्तयतु। कुत्र निपुणः? कस्मिन् विषये? धनुर्वेदे। धनुर्वेदे निपुणः। तर्हि निपुणः इति क्रियापदम् अस्ति वा? न। तर्हि क्रियापदं किमस्ति अस्मिन् वाक्ये? क्रियापदं दक्षतं नास्ति। नास्ति, किन्तु अस्माभिः तस्य अध्याहारः भवेत्। अस्ति इति चिन्तयतु। अस्ति अस्ति। तर्हि आकाङ्क्षा आरम्भे किम् अस्ति? कः अस्ति? रामः अस्ति। कीदृशः अस्ति? रामः स्वस्य धर्मस्य स्वजनस्य सर्वाणि विशेषणानि तत्र स्थापयितुं शक्नोति। स्पष्टं वा? तर्हि अग्रे अन्वयः इति चिन्तितम्। अधोभागे किम् अस्ति? So Ramah is the karta, karma is raksha,
न न न न न तथा न, रक्षिता इति रामस्य विशेषणं खलु। हा, अत्र कर्मरक्षा रक्षा कथं चिन्तयति भवती? कर्म न रक्षिता, ओके, विशेषणं नाट् रक्षिता इत्येव विशेषणं। विशेषणं। हा, कस्य रक्षिता इति प्रश्नः उदेति, हा, स्वस्य हा, स्वस्य धर्मस्य स्वजनस्य रक्षिता। तर्हि रक्षिता इति विशेषणं कस्य? रामस्य। रामस्य। अस्ति, कः अस्ति? रामः अस्ति। रामः अस्ति। कीदृशः रामः? रक्षिता राम। अस्ति। कस्य रक्षिता रामः अस्ति? तर्हि अन्यत् सर्वं वक्तव्यम्। ओके, ओके। पुनः कीदृशः? पुनः निष्ठितः। कुत्र निष्ठितः। निष्ठितः? धनुर्वेदे निष्ठितः। एतादृशम् आकाङ्क्षा भवितुमर्हति। अस्तु, तर्हि पुनः कीदृशः? वेदवेदाङ्गतत्त्वज्ञः। तत्त्वज्ञः। एतानि सर्वाणि विशेषणानि। अधोभागे किम् अस्ति? अन्वयः। तद्वय अस्माभिः चर्चितम् इदानीमेव। रामः स्वस्य धनसंग्रहः। अर्थः अपि दृष्टवन्तः। अधो किम् अस्ति अन्यत्? भावार्थः। रामः अनन्तरं स्वस्य धर्मस्य स्वजनस्य च रक्षिता, रामः वेदे वेदाङ्गे तत्त्वज्ञे। भावार्थः यत्र लिखामः तत्र पर्यायी पदानि उपयुज्य लिखामः। श्लोके साक्षात् यानि पदानि सन्ति तानि उपयुज्य लिखामः चेत् तद् अन्वयवाक्यं, तद् भावार्थः इति न। पदानां पर्यायी अर्थकानि यानि पदानि सन्ति तानि उपयुज्य भावार्थः। स्पष्टं? सर्वेषां कृते कृपया सर्वे अपि इत्यस्य विषये चिन्तयन्तु। अधोभागे अन्तिमः छन्दः। छन्दस्य विषये सर्वे जानन्ति, तस्य इदानीं बहु चर्चा मास्तु। केवलं कश्चन प्रश्नः अस्ति चेदेव चिन्तयामः। प्रश्नः नास्ति चेत् सर्वे कृपया तत्र लिखन्तु अवश्यं, किन्तु चर्चायाः आवश्यकता नास्ति इति मन्ये। अस्तु, प्रश्नः अस्ति वा कश्चन छन्दसः विषये? भवत्याः कश्चन प्रश्नः अस्ति वा नास्ति छन्दसः विषये? नास्ति। अस्तु, तर्हि अग्रे सरेम। तर्हि अन्यः कः वदति? अग्रिमस्य विवरणं कः करोति? प्रायः जेके महोदय, गुरुमहोदय, कस्य क्रमः विस्मृतवान्? अहं करोमि महोदय। करोतु कृपया। 15। दृश्यते वा? आं दृश्यते। तत्रापि ज़ूम् करोतु, ज़ूम् इन् करोतु कृपया। फ़ॉण्ट् उत्तमम्। आम्, श्लोकसङ्ख्या 15। सर्वशास्त्रार्थतद्वत्न्यः इतोपि ज़ूम् करोतु महोदय। इतोपि ज़ूम् करोतु कृपया। समीचीनं वा? आं महोदय, धन्यवादः। कृतमस्तु। सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः। पदच्छेदः। सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः। तर्हि पदच्छेदः कुत्र अभवत्? तत्र साधु अधीनात्मा एव, तत्रैव एकस्मिन्नेव स्थाने। उत्तमम्। पदपरिचयः। सर्वशास्त्रार्थतत्त्वज्ञः समस्तपदम् अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनान्तपदम्। स्मृतिमान् तकारान्त पुल्लिङ्ग प्रथमा एकवचनं पदम् एकवचनान्तपदम्। प्रतिभानवान् तकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनान्तपदम्। सर्वलोकप्रियः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचन समस्तपदम्। साधुः उकारान्त पुल्लिङ्ग प्रथमा एकवचनान्तपदम्। अधीनात्मा नकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनान्त समस्तपदम्। विचक्षणः अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनान्तपदम्। आकाङ्क्षा। कीदृशः पुरुषः अस्ति?
सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिवान् प्रतिभावान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः च अस्ति। अन्वयः रामः ईदृशः अस्ति। तत्र विशेषणः एव सन्ति। तत्र सर्वशास्त्रार्थतत्त्वज्ञः अस्ति, स्मृतिवान् अस्ति, प्रतिभावान् अस्ति, सर्वलोकप्रियः अस्ति, साधुः अस्ति, अदीनात्मा विचक्षणः च अस्ति। तर्हि अन्वयवाक्ये केवलं श्लोके यानि पदानि सन्ति तानि उपयुज्य तानि एव विशेषणानि। तर्हि किं भवति? रामः इति आवरणे लिखितुं शक्नुमः। रामः विशेषणानि उपयुज्य लिखन्तु। तत्र ईदृश अस्ति इति लेखनस्य आवश्यकता नास्ति। रामः आवरणे लिखतु, इन् ब्राकेट्स् रामः। आम्, अन्यत् सर्वं लिखित्वा अन्ते च अस्ति इत्यपि आवरणे अन्वयवाक्यः भवति। उत्तमम्। पदार्थः सर्वशास्त्रार्थतत्त्वज्ञः शास्त्राणां, तत्र दोषः अस्ति, शास्त्राणां निपुणः सर्वज्ञः च, स्मृतिवान् उत्तमा स्मृति यस्य अस्ति, उत्तमा स्मृतिः, प्रतिभावान् दिव्यबुद्धिसम्पन्नः, सर्वलोकप्रियः सर्वप्रजाप्रियः पुरुषः, साधुः सज्जनः, अदीनात्मा अदीनस्वभावः, विचक्षणः विवेकभरितः। अधीनस्वभावः इत्युक्ते किम्? दीनः नास्ति यस्य स्वभावः। वदतु महोदय। तर्हि अत्र एकं टिप्पणीं वक्तुम् इच्छामि। पदार्थः यदा वदति भवान्, तत्र अर्थनिमित्तं यत् पदं वयं तत्र वदामः तस्यापि विभक्तिः समानमेव भवतु। यद्यपि विस्तृतवाक्यं भवतु, तत्र न कोऽपि चिन्ता, किन्तु अत्र पश्यतु, स्मृतिमान् इति किमस्ति? प्रथमा विभक्ति एकवचनं विशेषणं खलु। अत्र उत्तमा स्मृतिः इति स्मृतिः इत्यस्य विषयः नास्ति खलु, अत्र रामस्य विषयः। तर्हि उत्तमा स्मृतिः, उत्तमस्मृतिः इति समस्तपदं वक्तुं शक्नोति भवान्। अवगतम्? उत्तमस्मृतिः इति एकमेव पदं। तर्हि स्मृतिमान् इत्यस्य स्थाने वयम् उत्तमस्मृतिः इति स्थापयितुं शक्नुमः। स्पष्टं वा? तावदेव। तथैव दिव्यबुद्धिसम्पन्नः, उत्तमं, तत्र न कोऽपि दोषः। सर्वलोकप्रियः सर्वप्रजाप्रियः, उत्तमं, साधुः सज्जनः, अदीनात्मा अदीनस्वभावः, तर्हि तत्र मध्ये विरामः मास्तु, एकमेव पदम्। तत्र मध्ये हाइफन् स्थापयतु, यदि तेन स्पष्टता भवति चेत्, नो चेत् किमपि मा स्थापयतु। महोदय, यत्र पदे समस्तपदमस्ति तस्य पदार्थ एव we have to। अस्तु, तर्हि तत्र विग्रहवाक्यं लिखतु यदि भवान् चिन्तयति चेत्। किन्तु तत्रापि विग्रहवाक्येपि यः प्रथमा विभक्त्याम् अस्ति तत्रापि सः एव विभक्ति भवतु। यथा उदाहरणार्थम् अत्र प्रथमपदं किमस्ति? सर्वशास्त्रार्थतत्त्वज्ञः। अत्र किं लिखितमस्ति? शास्त्रेषु निपुणः, नो चेत् शास्त्राणां सर्वज्ञः। सर्वेषु शास्त्रेषु निपुणः। उत्तमं, तावदेव, सर्वेषु शास्त्रेषु निपुणः। तर्हि प्रयोजनं किमस्ति? सर्वशास्त्रार्थतत्त्वज्ञः इति पदं श्लोके यत्र अस्ति तस्मिन् स्थाने अत्र यत् किमपि अस्माभिः चिन्तितमस्ति सर्वं स्थापयितुं शक्नुमः वा न वा? स्पष्टं? यदि श्लोकमस्ति, अत्र किमस्ति? सर्वशास्त्रार्थतत्त्वज्ञः रामः अस्ति इत्येव चिन्तयतु। सर्वशास्त्रार्थतत्त्वज्ञः रामः अस्ति। सर्वशास्त्रार्थतत्त्वज्ञः इत्यस्य शब्दस्य स्थाने शास्त्रे सर्वेषु शास्त्रेषु निपुणः इति स्थापयितुं शक्नोमि वा? शक्नोमि। सर्वेषु शास्त्रेषु निपुणः रामः अस्ति, तत्र न कोऽपि दोषः। अवगतम्?
अन्यत् उदाहरणं वदामि। स्मृतिमान् रामः अस्ति। स्मृतिमान् रामः अस्ति। तर्हि स्मृतिमान् इत्यस्य स्थाने उत्तमस्मृतिः वदामि चेत् न कोऽपि दोषः। उत्तमस्मृतिः रामः अस्ति। किन्तु यदि स्मृतिमान् इत्यस्य स्थाने उत्तमा स्मृतिः इति लिखामि चेत् उत्तमा स्मृतिः रामः अस्ति, तत्र दोषः भवति खलु? स्पष्टं वा? स्पष्टं महोदय। अस्तु, अग्रे। Mahoday, हाँ। is it preferable to break it to make the bhav arth very clear? करोतु, यथा भवतः विवक्षा या अस्ति तदनुगुणं करोतु। तत्र पृथक्तया लिखामः चेत् स्पष्टता भवति, तत्तु सत्यम्। किन्तु कश्चन जनः यदि समस्तपदम् एव पदार्थरूपेण वक्तुम् इच्छति नो तत्रापि न कोऽपि क्लेशः। अस्तु, धन्यवादः। हाँ, अग्रे। निदर्शनं भवति व्याकरणविषये सन्धिः साधुरधीनात्मा, साधुः अधीनात्मा, तत्र विसर्गसन्धि भवति। साधुस् अधीनात्मा प्रथमं भवति। तदनन्तरं सचजुषोः रुः सूत्रस्य उपयोगेन तत्र रकारस्य आगमनः भवति। साधुर् अधीनात्मा, उत्तमं। तत्र मेलनं भवति, साधुरधीनात्मा भवति। अत्र सूत्रे अत्र क्षम्यतां महोदय, अधीनात्मा इत्यत्र समस्तपदम्, अधीनात्मा इति समस्तपदम्। तत्र एक प्रश्नः अस्ति, तावत् कारणात् अत्र अहं लिखामि, लिखितवान्। अधीनः अत्र शब्दः अस्ति, अधीन, दीनम्, अधीनं, दूनम्, अधूनं, तत्कारणात् अधीनम् आत्मा, यस्य आत्मा यस्य अधीनः अस्ति, तत्कारणात् तत्र सन्धि कृतवान्, परन्तु सन्धिविच्छेद तस्य प्रसक्तिः नास्ति वा? सन्धि अस्ति, अवश्यमस्ति, क्षम्यताम्। अत्रापि सन्धि भवति, किन्तु कदा भवति? समस्तपदनिर्माणावसरे। यत् भवान् अत्र लिखितवान् तत्तु तत्र न कोऽपि दोषः, किन्तु अस्माकं लक्ष्यं तत्र नास्ति। इदानीं केवलं वाक्ये कुत्र सन्धि भवति इत्यस्यैव विवरणं करोतु। समस्तपदनिर्माणावसरे भवति वा न वा इति इदानीं मास्तु इत्येव। यथा भवान् लिखितवान् तत्र न कोऽपि दोषः। अस्तु, समासविषये सर्वलोकप्रियः, सर्वलोकानां प्रियः यः सः सर्वलोकप्रियः, तत्पुरुषः समासः। तत्र उत्तमपदस्य प्रसक्तिः अस्ति। अधीनात्मा, यस्य आत्मा अधीनः अस्ति सः बहुव्रीहि। पद प्रथमवान्तम् अन्ते पदस्य कोऽपि तत्र पूर्वपदस्य अन्तपदस्य उत्तरपदस्य उत्तरपदस्य एक प्राधान्यं नास्ति, तत्कारणात् बहुव्रीहि अस्ति। उत्तमं, बहु उत्तमम्। अस्तु, तावदेव महोदय। बहु उत्तमं, सम्यक्तया कृतं भवता। धन्यवादः। अस्तु, अग्रे सरेम। कस्य क्रमः अग्रे? मम अस्ति। हां हां। दृश्यते वा? आम्, दृश्यते। षोडश श्लोकः। सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्य सर्वसमश्चैव सदैकप्रियदर्शनः। पदच्छेदः अस्ति। सर्वदा अभिगतः सद्भिः समुद्रः इव सिन्धुभिः आर्यः सर्वसमः च एव सदा एकप्रियदर्शनः। उत्तमम्।
कुत्र कुत्र तत्र सन्धिः सर्वदाभिगतः अत्र अस्ति। अहं अग्रे वदति वा अग्रे सन्धिविषये? वदामि। अस्तु अस्तु अहम् अग्रे सरेम। सर्वदा अव्ययपदम् अभिगतः अकारान्तपुल्लिङ्ग प्रथम एकवचनं। सद्भिः सत् तकारान्तपुल्लिङ्ग तृतीय बहुवचनं। मरुत्व। समुद्रः अकारान्तपुल्लिङ्ग प्रथम एकवचनं। इव अव्ययम्। सिन्धुभिः उकारान्त स्त्रीलिङ्ग तृतीय बहुवचनं। आर्यः अकारान्तपुल्लिङ्ग प्रथम एकवचनं। सर्वसमः अकारान्तपुल्लिङ्ग प्रथम एकवचनं। तर्हि अत्र त्रि इति किमर्थं लिखितवान् भवान्? तृतीया खलु? तृ इति च अव्ययम् एव अव्ययम् सदा अव्ययम् एकप्रियदर्शनः अकारान्तपुल्लिङ्ग प्रथम एकवचनं। उत्तमम्। सन्धि अस्ति सर्वदा अभिगतः सवर्णदीर्घसन्धि अस्ति सर्वदा। श्लोकः एकवारं दर्शयतु महोदय। तत्र एकप्रियदर्शनः अस्ति वा? सदैकप्रियदर्शनः अस्ति श्लोके। अत्र विकल्पद्वयम् अस्ति महोदय। कदा यत्र कुत्रापि एव अस्ति सदैव अस्ति, अनन्तरं सदैक अपि सदैक अपि अस्ति। तत्र पाठान्तरम् अस्ति वा? अत्र न तथा न। तत्र अस्माकं शास्त्राणां पाठान्तराः सन्ति। कुत्रचित् अन्यः अपि भवितुम् अर्हति। यत्किमपि वयं स्वीकर्तुं शक्नुमः। सदैकप्रियदर्शन इति अस्ति। आमाम् अत्र लिङ्क् यत् वयं चिन्तयामः। अस्तु, श्लोके अस्ति तावदेव। अस्तु, सुनीता महोदय प्रश्नः आसीत् वा? सदा एक सदैक। तृतीयश्लोके अपि अस्ति एकप्रियदर्शनः इति पदमस्ति। उत्तमम्। मम पुस्तके सदैव प्रियदर्शनः इति पाठान्तरम् अस्ति। अस्तु, तस्य चिन्ता मास्तु। सर्वदा अभिगतः सवर्णदीर्घसन्धि। कः सवर्णे दीर्घः? पदार्थ उक्तवान् वा भवान्? पदार्थ अग्रिमे अस्ति। अस्तु। सन्धि अभिगतः सद्भिः। अभिगतः सद्भिः। तर्हि सर्वदा अभिगत तत्र किम् अभवत्? कीदृशः सन्धिः? उपरि गच्छतु एकवारं। श्लोके वा? न सन्धिविषये अत्र उक्तमस्ति। प्रथमं सर्वदा अभिगतः। तत्र सवर्णदीर्घ सूत्रं किम्? सवर्णे दीर्घः। पूर्वपरयोः एकादेशः। अस्तु। अनन्तरम् अभिगतः सद्भिः। अभिगतः सद्भिः प्रथमसोपाने अभिगतः सद्भिः ससजुषोः रुः भूत्वा अभिगतर् सद्भिः खर् अस्ति खरवसाने और विसर्जनीयः भूत्वा अभिगतः सद्भिः विसर्जनीयस्य सह भूत्वा अभिगतः सद्भिः वर्णमेलनं भवति। अभिगतः सद्भिः वाशरि विकल्पेन भवति। उत्तमं, बहु उत्तमम्। अनन्तरं तदेव अभिगतः सद्भिः समुद्रः। तावदेव। समुद्रः इव विसर्गस्य लोपः भवति। सत्सजुषोः रुः भूत्वा समुद्रर् प्रथमसोपानमस्ति समुद्रस् इव सत्सजुषोः रुः भूत्वा समुद्रर् इव भो भगो अधो अघो अपूर्वस्य योषि समुद्र इव लोपः शाकल्यस्य समुद्र इव। सम्यक् वा महोदय? अत्र भो भगो अघो अपूर्वस्य योषि अत्र किं भवति? अपूर्वस्य रेफस्य यकारः भवति। आम्, अशिपरे। महोदय अत्र एव मम प्रश्नः आसीत्।
JK महोदय भवान् तत् विसर्गसन्धि अपि प्रदर्शयतु कृपया। अत्र स्पष्टीकरणं आवश्यकं वा? शक्नुमः अधुना। लोपविषये वा? तत् तृतीय अनन्तरं पञ्चम तृतीयभागः अत्र अधः अधः अस्ति इतोपि। नास्ति महोदय। न इतोपि गच्छतु महोदय, अधः गच्छतु। अग्रे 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 नास्ति। गच्छतु। अन्यत् लिङ्क् भवति। एकनिमिषम्। चाट् मध्ये लिङ्क् प्रेषितवती प्रायः भवति। कस्मिन् पुटे? एतदेव। आमाम्, एतदेव। तो महोदय, भवान् यदा पूर्वम् उक्तवान् तृतीय अंशः अस्ति, अनन्तरम् अह अस्ति, अनन्तरम् आह अस्ति किल, तत् भिन्नरीत्या भवान् प्रथमं पाठितवान्। यदा सूत्रः भवति तदा कथं योजयामः महोदय? तर्हि कुत्र पुनरेकवारं प्रश्नः? न भो भगो अगो अपूर्वस्य तत् अह अस्ति, अनन्तरं भेदाः सर्वाणि अत्र अपूर्वस्य तत्र सन्ति किल, सर्वाः भेदाः अत्र किल। अकार आकारस्य, आम् सत्यम्। अकार आकारः वृत्तः तु न भवति, तस्य उदाहरणं नास्ति। एतत् किं वदति? योः अशि, रोः अशि, आम् रकारस्य। एतेषां भो भगो अघो एतेषां परस्य तथा पदान्ते विद्यमानस्य अवर्णात् परस्य रूः इत्यस्य अश्। अस्तु, यकारादेशः भवति। सत्यम्। अनन्तरं JK महोदय अधः गच्छतु कृपया। अत्र लोपः शाकल्यस्य यदि अत्र हश् वर्णाः स्वीकुर्मः, यद्यपि अशि शाकल्यस्य इति लिखितम्, अत्र अच् अस्ति, अनन्तरं हश् अस्ति किल। सत्यं। तो अच् अस्ति, लोपः विकल्पेन लोपः शाकल्यस्य। अनन्तरं यकारस्य लोपः। सत्यं। तेन कारणेन विसर्ग अपगच्छति। अनन्तरं हश् सर्वेषाम्। अनन्तरं एतत् यदा विसर्गस्य अनन्तरम् इच् अस्ति, तत् कथम् एतत् सूत्रस्य प्रयोगः भवति महोदय? यकारस्य लोपः वा? उदाहरणं वदतु किञ्चित्। न, अत्रैव इकारः अस्ति किल, इकारः इच् वर्णः। अनन्तरम् अन्यत् विकल्पः अत्र अस्ति, यदि अह अनन्तरम् आ वा इच् अस्ति। सत्यं। तर्हि भेदः किम्? अत्र भेदः कः? द्वयोः समान सूत्रम् एव वा, नो चेत् समानमेव कार्यं कुर्वन्ति? तत्र भेदः कः द्वयोः? उपरि गच्छतु JK महोदय। अत्र विकल्पद्वयम् अस्ति किल, यदि अह अत्रैव आह अच् वा हश्, अह आ इच्। Mahodaya, can I explain? वदतु। I guess the question is if it's okay, I speak in English.
I'm allowed. वदतु Because महोदय. I can't speak very fluently, so Shamitam. I think the question was that this shlok talks about apurvasya. Apurvasya atra means all the 18 ashtadash varna of akar. So if we go stepwise in this sutram, and we first with ashi present, You can stay it at the says- same location, JK Mahoday. I think go up where it was. Okay. Go up where there we had the and a. Just go a little bit up, 2 lines up. Atreva. Stay there. So in the first step, everything applies to all the akars, provided you have ashi after, then the ref gets displaced with yakar. That's step number 1. Case Then- number 1. Case number 1. Visargat purvam akarah asti iti. Okay. If we go, or it can be akar also. Satyam. Dvitiya sopanam atra dattam asti khalo. Right. It can Prathama be vikalpah visargat purvam akarah. Parapadasya prathama varnah ash pratyaharasya kaschana varnah. slight disagreement, Madhe. It could be a also, it could be a also. सत्यम अत्रैव दत्तमस्ति खलु द्वितीयं किम् अस्ति विसर्गात् पूर्वम् अकारः अस्ति चेत् तस्मात् परपदस्य प्रथमवर्णः अश् प्रत्याहारस्य कश्चन वर्णः भवितुम् अर्हति किन्तु तत्र एव अपवादरूपेण अतोरोरुप्लुतादप्लुते आगच्छति. Right. So that only covers a small section, or maybe you can call it a big section. And the section that it covers where ukar comes in is just specifically if a is present before, after that if it is also akar only, or if it is hush, then you have ut. But then it leaves, that's an exception, but then it leaves everything which is second part of this shloka, which is akar and ich. Satyam. Ach. Ich nasti. Akar athva ich. So that basically also says, okay, in that case also you have a lope of the visarga. Satyam. So tatra Yakar gets yakarasya wiped out. lopah na va? Tatra When we say yakarasya- lopa, then yakar gets wiped out and you only are left with nothing, no visarga there where yakar existed. आम्. यकारस्य लोपः केन सूत्रेण भवति? Next one. लोपः शाकल्यस्य हलि सर्वेषां. Yeah. So that is gone, right? Yakar is gone and you are left without visarga when ya is gone. तर्हि अत्र कः प्रश्नः? That also then applies to step number 3. In this case, where you have, if you, JK Mahoday, go. न किञ्चित् भ्रान्तिः तत्र आसीत् महोदय स्पष्टीकरणाय भवान् कः प्रश्नः मया न ज्ञातम् इदानीं पर्यन्तं? विकल्पद्वयम् अस्ति किमर्थम् अत्र एकः एव सूत्रः अत्र भवति एकनिमिषं किं कुर्मः अहं मम वर्ड डॉक्युमेंट स्क्रीन शेयर करोमि तत्र लिखामि कुत्र विकल्पः अस्ति चिन्तयामः तथा कुर्मः वा तदेव कुर्मः वा अन्यत् किमपि प्रयोजनम् अवश्येन महोदय अवश्यम् अस्तु एकनिमिषं तर्हि प्रेजेंट नाउ एंटायर स्क्रीन दृश्यते मम अत्र हेडर किमर्थम् आगतः तथैव एकनिमिषं लिपिका फॉन्ट अपि वदतु तर्हि इदानीं विसर्गात् पूर्वम् अकारः भवतु नो चेत् आकारः भवतु इति प्रथमः अत्र तस्मात् परम् अश् भवेत् इति खलु अशि परे मध्ये विसर्ग इति चिन्तयतु तर्हि अत्र विकल्पद्वयं पूर्वम् अकारः अस्ति आकारः अस्ति इति चिन्तयतु
पूर्वपदस्य अन्तिमवर्णः विसर्गात् पूर्वम् आकारः, अन्तिम नास्ति विसर्गात् पूर्वम्। अत्र अश् प्रत्याहारस्य कश्चन वर्णः अशि परे, तर्हि किं भवति अत्र भो भगो इत्यनेन सूत्रेण विसर्गस्य स्थाने यकारः, यकार, रेफस्य स्थाने रेफस्य स्थाने यकारः आगच्छति। तस्य अनन्तरं लोपः शाकल्यस्य किं वदति? यकारस्य अश् अच् अच् वा हश्? लोपः शाकल्यस्य नो चेत् हलि सर्वेषाम्, आमां। तेन यकारस्य लोपः भवति। उदाहरणार्थं किं? बालाः अत्र, बालः गच्छति, बालाः गच्छति, बालाः इति चिन्तयामः खलु, बालाः अत्र इति एकम् उदाहरणम्। अत्र किं भवति? बालाः इति आकारः अस्ति विसर्गात् पूर्वं, तर्हि विसर्गस्य स्थाने ससजुषोः रुः, रेफस्य स्थाने यकारः, तर्हि लोपशाकल्यस्य इत्यनेन लोपः। सत्यं? प्रथमम् उदाहरणं। द्वितीयम् उदाहरणं बालाः गच्छन्ति। अत्र किं किं भवति? हलि सर्वेषां, हलि सर्वेषाम् इत्यनेन तावदेव सा एव प्रक्रिया, तर्हि बालाः गच्छन्ति इति भवति। अत्र कश्चन भ्रमः क्लेशः नास्ति। तर्हि द्वितीयं किमस्ति? अत्र विसर्गात् पूर्वम् अ इति अस्ति इति द्वितीयः, परम् अश् भवतु। तर्हि अत्र यदि चिन्तयामः तर्हि किं किं भवितुमर्हति? पूर्वम् अकारः, अनन्तरम् अकार। अश् किमर्थं भवति? सूत्रे तु साक्षात् अशि एव अस्ति खलु, भो भगौ अगौ अपूर्वस्य। आमामां, परन्तु अन्यविकल्पः अस्ति। सत्यं सत्यं, तत्र विकल्पत्रयम् अकार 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 आकार अकार अच् भवतु, अनन्तरम् अकारः एच् वा, स्पष्टम्, एच् भवतु, एच् अनन्तरम् एच् नास्ति चेत् हश् भवति। एते विकल्पाः। स्पष्टम्? तर्हि अ अस्ति चेत् किं भवति? अत्र अतो आगच्छति, अतो रोरुप्लुतात्, तेन अन्यत् कार्यं भवति, रेफस्य स्थाने उकारः इति। तर्हि इति अपवादम् अस्ति, तस्मात् कारणात् इत्यस्य चिन्ता मास्तु। स्पष्टम्? तर्हि अत्र किं किम्? अकार आकार अकार एच् अनन्तरं हश् भवति इति। हश् इत्यस्य किमस्ति? हलि सर्वेषां, भो भगो हलि सर्वेषां वा? भो भगो सत्यं, तदनन्तरं हलि सर्वेषां, हलि सर्वेषां। तर्हि इत्यत्र लोपः नित्यमस्ति, इत्यत्र लोपः विकल्पेन अस्ति। सूत्रं किं? लोपः शाकल्यस्य एव सूत्रं। लोपः शाकल्यस्य, आमाम्। अत्र उदाहरणं द्रक्ष्यामः। बालः, कानि सूत्राणि अत्र अत्र अस्ति? एकनिमिषम्, उदाहरणं स्पष्टीकरोमि। बालः आगच्छति, अत्र किं किं भवति? बालः बालय इति भवति, आगच्छति इति स्पष्टमस्ति खलु? स्पष्टं भवति। तर्हि अग्रे किं? बहु दीर्घ जातः, दृश्यते। अत्र किं भवति इदानीम्? एतावत्पर्यन्तं कैः सूत्रैः एतत् परिवर्तनं जातं? बालस् आगच्छति, ससुजुषोः रुः, भो भगो तेन यकार। इदानीं किम्? इदानीं लोपः शाकल्यस्य। तत्र लोपः शाकल्यस्य किं वदति? विकल्पः अस्ति। अत्र बाल आगच्छति इति एकं, तथैव बाल यागच्छति इति भिन्नम्। अत्र न दोषः, एतदपि समीचीनमेव रूपम्। एतादृशानि रूपाणि सामान्यतया न दृश्यन्ते, सः भिन्नः विषयः, किन्तु अत्र न दोषः। स्पष्टं वा?
Yes, स्पष्टं महोदय. हा तर्हि अन्यत् अस्ति बालः आगच्छति बालः गच्छति इत्येव अस्ति चेत् किम्? क ख ग इति हल् मध्ये अस्ति न? अत्र किं किं भवेत्? ग तो हश्वर्णः वा तत्? हश् मध्ये अस्ति खलु? आमां. जपगढदेश क ख ग. न तत् दृष्टवन्तः. अस्तु बालै. आम्. इदानीं किम्? लोपः नित्यं लोपः शाकल्यस्य साली सर्वेषां. तेन किम्? हलि सर्वेषां बालक गच्छति. एकनिमिषम् अत्र महोदय उत् आगच्छति. आमामाम् अत्र किं भवति? अत्र अकारः अस्ति. आम् अत्र भिन्नः. एतादृशम् उदाहरणम् अत्र उत् आगच्छति. क्षम्यताम्. आमाम् एतत् समीचीनं नास्ति. अत्र न तावदेव अन्यत् किमपि नास्ति. सत्यं सत्यम्. अत्र अतोरोरुप्लुतात् भवति. अतोरोरुप्लुतात् न हलि च यथा हलि च इत्यनेन बालो भवति. न न न न हसि च क्षम्यताम्. हसि च किं वदति? हसि च बालर् गच्छति. अनन्तरं रेफस्य स्थाने उकारः हस् अस्ति इत्यस्मात् कारणात्. हसि च इत्यस्य कानि निमित्तानि? विसर्गात् पूर्वम् अकारः अनन्तरं विसर्गः. विसर्ग एव लिखामि अत्र. अत्र हस् वर्णः भवतु इति निमित्तं. तस्मिन् प्रसङ्गे किं भवति? रेफस्य उकारः. विसर्गस्य तु अत्र रेफ भवति खलु. रेफ एव लिखामि अत्र. इति निमित्तम्. अतः परस्य रेफस्य उकारादेशः भवति कदा? हसि परे. केवलम् अतः परस्य न तु आकारस्य. That is the exception for the. स्पष्टं वा? For Bho Bhago, this is the exception. If there is an before, सत्यं. that is the exception. Otherwise, everything applies for the previous. अतोरोरुप्लुतात् नो चेत् हसि च. द्वयेपि लिखामि अत्र. भो भगो अघो अपूर्वस्य योषि. अत्र विसर्गात् पूर्वं यदि अकारः अस्ति चेत् तत्र भिन्नं कार्यं भवति. कदा भवति? अत् भवतु नो चेत् हस् भवतु. स्पष्टं नास्ति वा? पुनरेकवारं गच्छामः. विसर्गात् पूर्वम् आकारः अस्ति चेत् स्पष्टमस्ति वा? आकारः विसर्गः अस्ति चेत् अनन्तरम् अश् अस्ति चेत् तत्र कोऽपि भ्रमः नास्ति. यथा बाला गच्छति एतादृशानि उदाहरणानि दृष्टवन्तः. बालाः आगच्छन्ति बालाः गच्छन्ति. तत्र बालाः आगच्छन्ति अस्ति चेत् अच् मध्ये, गच्छन्ति अस्ति चेत् हस् मध्ये. पूर्वं विसर्गात् पूर्वम् आकारः अस्ति. तत्र यकारादेशः तस्य लोपः. तत्र न कोऽपि क्लेशः. यदि विसर्गः पूर्वम् अनन्तरम् अश् अस्ति चेत् किम् इति प्रश्नः. स्पष्टम्? अत्र विभागत्रयं कृतम् अस्माभिः. अकारः अग्रे अकारः अकारः आकारः नो चेत् इच् अनन्तरम् अकारः हस्. इच् महोदय. क्षम्यताम्. अत्र इच्. अत्र अकारात् इत्यत्र किं भवति? अतोरोरुप्लुतात्. सत्यं? तथैव अत्र हसि च.
स्पष्टं वा? अनन्तरम् अतोरप्लुतादप्लुते अश् मध्ये के भवति? अकारः, आकारः, इच्, अच् पर्यन्तं गतवन्तः वयं। तदनन्तरं हश् इत्यत्र सर्वम् अश् इत्येतेषां गणना अभवत्। कुत्र अस्ति भवत्याः प्रश्नः? द्वितीय विकल्पः अत्र अकारः आ इच् तत्र एव। हा, अत्र किं सूत्रं कार्यं करोति? भो भोगो एव। इत्यनेनैव सूत्रेणैव खलु? केवलं यकारस्य लोपः। न न न, रेफस्य यकारादेशः। एतत् सूत्रं किं वदति? केवलं रेफस्य यकारादेशः। हा, तस्य लोपः भवतु अनन्तरं। विसर्गात् पूर्वम् अकारः अस्ति चेत् तत्र यदि अनन्तरम् अकारः अस्ति, परपदस्य प्रथमवर्ण अकारः अस्ति चेत् अतोरोरुप्लुतादप्लुते, तेन विसर्गस्य उकारादेशः, रेफस्य उकारादेशः, क्षम्यताम्। एतस्य उदाहरणं किम् अस्ति? बालः अत्र, किं भवति? बालोऽत्र। किं भवति इत्यस्य? ओकारः एतादृशं खलु सर्वं भूत्वा आहत्य। अत्र उदाहरणं बालः गच्छति। अत्र बालो गच्छति। अत्र किं भवति? अत्रापि बालः आगच्छति इति चिन्तयतु। आगच्छति, अत्र किं? बाल आगच्छति। बाल आगच्छति विसर्ग यकार। नो चेत् बालः आगच्छति इत्यपि भवेत्। इत्यपि समीचीनं। बो भगो एव अत्र द्वितीय सत्यं। तृतीय विकल्पे अतोरोरप्लुतादप्लुते। अत्र वा? तृतीय हश् न, हसि च। हसि च। ओ हसि च। हसि च। हसि च किं वदति? अत्र अष्टाध्यायीं दर्शयामि एकवारम्। हसि च किं वदति? अप्लुताद् अतः रोः उत् हसि परे। अतः रोः उत् हसि परे। उदाहरणार्थं रामः गच्छति, रामो गच्छति। यद्यपि अत्र अतः रोः इत्येतेषाम् अनुवृत्तिः यथा वयं दृष्टवन्तः खलु। स्पष्टम्? अतोरोरुप्लुताद् एतस्मात् पूर्वमेव अस्ति। कदा कार्यं करोति? रामः अस्ति, तस्मिन् प्रसङ्गे विसर्गात् पूर्वम् अत् अस्ति, परपदस्य प्रथमवर्णः अ अस्ति, तर्हि अतोरोरुप्लुतादप्लुते। यदि परपदस्य प्रथमवर्णः अकारः नास्ति, एतस्मिन् सूत्रे किमस्ति? केवलम् अतिपरे। अत्र अस्ति खलु, केवलम् अतिपरे। अतोरोरुप्लुतात् अतिपरे एव केवलम्। परपदस्य प्रथमवर्णः केवलम् अकारः। अकारस्य षड्भेदाः भवतु, नाम तत्र न कोऽपि क्लेशः, किन्तु केवलम् अकारः। परपदस्य प्रथमवर्णः अकारः नास्ति, तर्हि किं किं भवितुमर्हति? आकारः, नो चेत् एच्, नो चेत् हश्, नो चेत् हल् इति चिन्तयतु। एतत् सूत्रं किं वदति? हश् यदि अस्ति परपदस्य प्रथमवर्णः यथा ग, तस्मिन् दशायामपि रेफस्य उकारः। स्पष्टं? स्पष्टं भवति।
यदि हश् नास्ति अकारः नास्ति तर्हि के अवशिष्टाः आकारः नो चेत् इच्। यदि अकारः नास्ति हश् नास्ति तर्हि के अवशिष्टाः अच् मध्ये अकारं विहाय आकारः तथैव इच्। तर्हि अत्र किं भवति भो भगो अघो। भो भगो अघो किं वदति भो भगो अघो इत्यस्य चिन्ता मास्तु अघस्यपि चिन्ता मास्तु अपूर्वस्य रोः अशि परे यकारादेशः। उदाहरणं साधारण उदाहरणं रामः आसीत् रामः आगच्छति इति वयं चिन्तितवन्तः खलु। रामः आसीत् अत्र रामः यथा पूर्वं वयं दृष्टवन्तः परपदस्य प्रथमवर्णः आकारः अस्ति। अतोरोरुप्लुतादप्लुते कार्यं करोति वा नास्ति। किमर्थम् अकारः नास्ति सत्यम् अत् नास्ति अतोरोरुप्लुतादप्लुते कार्यं न करोति। किमर्थम् अत्र अत् नास्ति सत्यं। तथैव हसि च इत्यपि कार्यं न करोति। किमर्थम् अत्र हश् नास्ति। परन्तु अत् मध्ये भेदाः अपि अस्ति किल। अत् मध्ये अकारस्य एव भेदः आकारस्य न केवलं ह्रस्वकारं सूचनाय एव अत् तपरकरणं कृतं। तत्र त योजितं। किमर्थं त योजितम् अत्र एकवर्णः एव। अत्र अति इति उक्तम् अस्ति इत्यनेन किं सूचितं केवलं ह्रस्वकारस्य भेदाः। ह्रस्वकारस्य अपि षड् भेदाः सन्ति स्वरित उदात्त अनुदात्त अनुनासिक अनुनासिक। तेषां विषये चिन्ता मास्तु केवलं ह्रस्व एव अकार न दीर्घः न तु प्लुतः। तस्मात् कारणात् एव अत्र अत् उक्तम् अस्ति खलु। स्पष्टम्। आम् आं महोदय। उत्तमम्। इतोपि प्रश्नाः सन्ति चेत् यूबी महोदय अस्ति अत्र। चिन्तयामः। I had asked the same question when we were studying this and you explained it at that time, and there was an explanatory another shlok sutram rather you had mentioned which explained when do you accept all the varnas and when you don't. सावर्ण्यं कदा अस्ति इति। स्मरामि तत्। अस्तु उत्तमं। तर्हि समयः जातः। एतेन सन्धिविषयस्य पुनरेकवारं स्मरणम् अभवत् इति मन्ये। तेन यदि किमपि क्लेशः भवति भ्रमः भवति चेत् उत्तममेव। तेन किं भवतु भ्रमः भवति चेत् पुनरेकवारं पठनमेव भवतु न तु अन्यत् किमपि। अस्तु अस्तु। तर्हि अत्र कस्य पठनम् अभवत् अत्र JK महोदयस्य सर्वं समाप्तं वा महोदय? अनन्तरम् अस्ति। किम् आसीत् तत्र अनन्तरं? समासः अस्ति सन्धि बहूनि सन्ति। अस्तु पुनरेकवारम् आगामि कक्षायां वयं कृतम्। अग्रिमायां कक्षायामेव द्रक्ष्यामः वा? अस्तु तर्हि अत्र समापयामः। अग्रिमे सप्ताहान्ते कक्षा न भविष्यति तदनन्तरमेव मेलिष्यामः। तस्मात् पूर्वम् एकं मम प्रश्नः अस्ति निवेदनमस्ति। चिन्मया मिशन् मध्ये बालानां कृते अपि संस्कृतकक्षाः भवन्ति खलु। तत्र पर्यायी शिक्षकरूपेण कोऽपि आगन्तुं शक्नोति वा इति प्रश्नः। तत्र कक्षा चतुष्टयमस्ति इदानीं बालानां कृते एव। तत्र शिक्षकाः अपि सन्ति 4, किन्तु यदा कदा पर्यायी शिक्षकस्य सह पाठकस्य सह शिक्षकस्य आवश्यकता भवति चेत् अत्र भवत्सु कोऽपि तत्र आगन्तुं शक्नोति वा इति प्रश्नः चिन्तयन्तु कृपया। यदि कोऽपि आगन्तुं शक्नोति चेत् वदतु। सा कक्षा कदा भवति इत्युक्ते 3:15 to 4:15
भाषावर्गः कदा भवति, कोऽपि स्मरति वा? शनिवासरे वा महोदय? शनिवासरे एव। अत्र एकनिमिषं दर्शयामि, एकनिमिषम्। अस्मिन् वर्षे समयस्य परिवर्तनम् अभवत् किम्? आम्, किञ्चिदेव। बालविहार अत्र, आम्, हा, अत्र पश्यतु। सेन् रेमोन् मध्ये शनिवासरे कुत्र सेन् रेमोन् मध्ये मध्याह्ने खलु? अत्र सेन् रेमोन् मध्याह्ने 2:45 to 3:45 बालविहार भवति, तदनन्तरं 3:45 to 4:45, अनन्तरं शिशुविहार तथैव नवमकक्षापर्यन्तं। तर्हि अत्र पादोन-3वादनतः पादोन-4वादनपर्यन्तं कक्षाचतुष्टयं भवति। तत्र स्तराः किं महोदय? स्तराः तु तत्र बालानां कृते एव आरम्भिकी पुस्तकानि एव पाठयामः। किमस्ति तानि पुस्तकानि? आम्, अयनम्, आम्, अयनं प्रपद्य, अयनं तदेव सारिणी, अयनं सारिणी एव, क्लेशकर किमपि नास्ति। महोदय, अस्माकं वर्ग असमये मम चिन्तनमस्ति, यः समयः अस्ति इदानीं तदैव अग्रे अपि तस्मिन् समये एव मेलिष्यामः इति। रविवासरे वा? रविवासरे 4 यस्मिन् समये वयम् इदानीं मिलितवन्तः तस्मिन् एव समये अग्रे अपि कर्तुं शक्नुमः। आं महोदय। क्लेशः तु नास्ति तेन। नास्ति महोदय। सम्यक् अस्ति महोदय। सम्यक् वा? तर्हि अत्र के पाठितुं शक्नोति चेत् कृपया सूचयन्तु। इदानीमेव अस्ति वा कस्यापि किमपि? अहं कर्तुं शक्नोमि महोदय। उत्तमम्, उत्तमं। तर्हि अन्यः कश्चन? पर्यायरूपेण वा? पर्यायरूपेण एव, आमाम् आम्, पर्यायरूपेण पर्यायरूपेण आरम्भं कुर्मः। अग्रे यदि आवश्यकता भवति चेत् अन्या अपि कक्षा योजनीया भवति चेत् अवश्यमेव प्राथमिकरूपेण एव। महोदय, किमपि फार्म्स् अस्ति चेत् तदपि करोमि। आमाम्, अस्तु। अन्यस्य अस्ति वा कस्यचित् समयः? किं चिन्तयन्ति भवन्तः? समयः नास्ति वा कथं वा पाठयामः इत्यस्य विषये मनसि सन्देहः अस्ति? Confidence is 0. न कान्फिडेन्स् विषये तु इतः भवन्तः बहु पठितवन्तः इतः पर्यन्तं। बालानां कृते पाठनाय तु किमपि सर्वेषां सम्पूर्णसज्जता अस्ति। You have to speak in Sanskrit for 1 hour. न, बालानां कृते तथा नास्ति। इदानीं यावत् शक्यं कृपया संस्कृतेनैव पाठयतु, किन्तु तत्र यदि आवश्यकं भवति चेत् अन्येषां भाषाणामपि योजनं भवितुम् अर्हति। अन्यासां समयः नास्ति वा अन्येषां कृते? चिन्तनं करोतु तर्हि कृपया, मां सूचयतु अनन्तरम् ईमेल् माध्यमेन। अस्तु, स्थगयामः अत्र। तर्हि अन्तिमां प्रार्थनाम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। हरि ओं, नमः सर्वेभ्यः। पुनर्मिलामः। धन्यवादः। धन्यवादः महोदय। धन्यवादः महोदय।